రాధేకృష్ణ. ఓం శ్రీ గురుభ్యో నమః. నారాయణీయం దశకం నంబర్ 42 చకటాసురవతం ట్యూన్ మోక్ష. कदा विजन्मर्क्षदिने तव प्रभो निमन्त्रितज्ञातिवधू महीसुरा महानसस्त्वां सविदे निधाय सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालक प्रभीतिसङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्राविभवत् समीपतः परिस्फुटद्धारुचटच्छटारवः ततस्तदा कर्णणसम्भ्रमश्रम प्रकम्बिवक्षोजबरा निरजाङ्गणाः भवन्तमन्तर्ददृशमन्ततः विनिष्पदद्धारुणदारुमध्यकम् शिशोरहो किमभूदिधृतं प्रदाव्यनन्तः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलाध्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयो विशङ्कटं यच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरा स्वदीक्षकाः कुमारकस्यास्य पयोदराधिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीशते पालकबालका जगुः धिया तदा किञ्चित् जानदात्मितं कुमारकाणाम् अतिदुर्घटं वचः भवत्प्रभावाविदुरैरितीरितं मणाकिवासाङ्क्यतदृष्टपूतनैः प्रबालताम्रं किमिदं पदं क्षतं सरोजरं यौनुकरौ विरोजितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशुरङ्गना जनाः अये सुतं देहि जगत्पतेः कृपां तरङ्गपादात् परिपादमध्यमे इति स्म सङ्गृह्य पिता त्वदङ्गकं मुहुर्मुहुः सृष्यति जातकण्टकः अणो निलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवं प्रपूजितैस्तत्र ततो द्विजादिभिः विशेषतो लम्बितमङ्गलाशिषः व्रजनिजै बाल्यरसै विमोहयन् मरुत्पुराधीशरुजां जहीहि मे. श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः. राधेकृष्ण.